श्रीशैलपुरनिवास पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ भ्रामरी नाथ कर्तव्यं दैवमानिकम्। श्रीशैलपुरनिवास पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ भ्रामरी नाथ कर्तव्यं दैवमानिकम्। उत्तिष्ठोत्तिष्ठ गौरीश उत्तिष्ठ नागभूषण। उत्तिष्ठ ज्योतिर्लिङ्गा त्रैलोक्यं पावनं कुरु। मातः प्रसीद सदया माधुर्यमूर्ते। शिवे प्रेमानुरागरञ्जितपदे। मातः प्रसीद सदया माधुर्यमूर्ते। शिवे प्रेमानुरागरञ्जितपदे। वात्सल्यदीप्ते भ्रामरी नामरूपे। श्रीशैलनाथ दयिते तव सुप्रभातम्। तव सुप्रभातमरविन्दलोचने। महाद्भुत भ्रामरी नामयुक्ते। महामते सर्वजनपूजितपदे। श्रीशैलनाथ दयिते दयानिधे। सप्तर्षिगणाः समुपास्य सन्ध्याम्। आकाशसिन्धुकमलानि मनोहराणि। आदाय तव चरणयुगमर्चयितुं प्रपन्नाः। श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम्। गायन्ति विबुधाः तव नाम स्तोत्रम्। पठन्ति प्रमदाः भवनमकचमकम्। द्वारे वसन्ति जनास्तव दर्शनार्थम्। श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम्। सुप्रभातकिरणाः पूर्वाद्रिपीठे। भेरीनिनादडमरुध्वनिकम्पनाः। प्रहृष्टमनाः सद्भक्तवर्याः। श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम्। संसिद्धाः गन्धर्वकिन्नरयक्षगणाः। संसिद्धमभिषेकादि अभ्यङ्गनस्नानतीर्थाः। समलङ्कृततोरणाः बिल्वदलहाराः। श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम्। हे शङ्कर त्रिनयन त्रिशूलपाणे। विश्वेश्वर विश्वरूप विश्वम्भर पिनाकपाणे। कैलासनाथ गङ्गाधर चन्द्रमौळे। श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम्। महिमान्वितमूर्ते महोज्ज्वल दिव्यदीप्ते। मदनारे महेश्वर महाकीर्ते। भ्रमराम्बिका प्रणय पावन चक्रवर्ते। श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम्। हे नीलकण्ठ बिल्वार्चित पादयुगला। करुणाकर कालकण्ठ सशङ्खपाणे। शम्भो त्रिपुरवैरे त्रैनेत्रमूर्ते। श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम्। विश्वेश्वर विराजित विश्ववन्द्या। अभयङ्कर शरणागत पारिजाता। प्रणवस्वरूप प्रमथार्चित पादयुगला। श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम्। श्रद्धानुकूलाः तव भक्तवृन्दाः। सद्भक्तिमनाः तव भक्तवर्याः। भस्मत्रिपुण्ड्रसमलङ्कृतफालभागाः। श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम्। कैलासवास श्रीशैलपुरनिवास। भ्रमराम्बिका हृदय शयनेश ईशा। भोगे विभूष भव्य गुणविशेषा। श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम्। श्रीशैलशिखरं दृष्ट्वा पुनर्जन्म न विद्यते। ज्योतिर्लिङ्गदर्शनमात्रेण प्रणश्यन्ति पापानि।
परमेश्वर नाम जपेन लभते च मोक्षम् शिरसा नमामि श्रीशैलवासम् हे देवदेव रजताचलहृन्निवास विषकन्धर विरूपाक्ष विश्वनाथ श्वेताम्बरधर विभूषित नागकण्ठ श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम् जटाधर कठोर व्रतविधान त्रिभ्रुकुटी विलसत् सुमेरुचाप नारायण प्रिय हे ब्रह्मादिसुरवन्दिता श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम् दक्षयज्ञ विनाशहर भवभयहर भवपापनाशनहर त्रिपुरसंहर अरिषड्वर्गहर सुमनोहर सौम्यरूप श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम् निशाचरगण विनाश हे हरिप्रिया प्रेतप्रलय भूविहार भुवनपाल समस्त विश्व परिपालक चित्स्वरूप श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम् विश्वेश्वर विश्वरूप हे विभवमूर्ते नन्दीश्वर प्रमथ सेवित प्रणवमुख नटराज प्रणय ताण्डव लीला विनोद श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम् कात्यायनीश नादाम्बुधि शयन ईशा हे लिङ्गमूर्ते तुम्बुर नारद स्वर विकास हे परमपुरुष प्रपूजित पादयुग्म श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम् वेदाद्भुत वेदवेद्य वेदवन्दित निगमागम विनुत सर्वोपनिषद्विदित मुनिमानस प्रणवदीप्ते हे दक्षिणामूर्ते श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम् धामाश्रयन्ति वैदिकाः अर्थितशुभाः निनदैः विहङ्गाः निर्वहति रागाः समाश्रयन्ति सकलाः समर्पितमनाः श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम् स्वामिन् देवादिदेव दैवपते सुरासुर यक्ष गन्धर्वार्चित पावनाङ्घ्रे हालाहलधर हे हैमवतीपते श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम् दयासागर हे दानव संहर दारिद्र्यनाशक दैत्य विनुत पृथ्वीरथवाहन हे भस्म भरित श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम् कैलासप्रिय हे भुवनपालक ज्योतिर्लिङ्गधर हे नीलकन्धर कन्दर्पदर्पहर हे दाक्षिण्य गुणशोभित श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम् अनाथनाथ हे दशकन्धर सेवित भवतापहरण भय विनाशक पार्वतीश भक्त हृदय परिपालक स्कन्द जनक श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम् जगत्पते हे अर्धनारीश्वर मूर्ते जगदीश्वर जगत्प्रलय जाह्नवीश जय जयध्वान महातरंग सहित श्रीशैलक्षेत्रमूर्ते तव सुप्रभातम्
Poषणं
सुखवेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवसकृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानः पापो पापो भवति सर्वत्राधीयानोपविघ्नो भवति नद्यां प्रतिमासन्निभौ वाजत्वा ससिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स्तुष्टुवागुंसस्तनोभिः यशेम देवहितैयदायुः स्वस्ति न इन्द्रो वृद्धश्रवः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नः साक्षो वैष्णवेः स्वस्ति नः बृहस्पतिर्दधातु ॐ शान्तिः शान्तिः शन्नो इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः आकाशशरीरं ब्रह्मा सत्यात्मप्राणानामम् शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास्व पृथिव्यन्तरिक्षं द्यौर्दिशोऽवान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपौषधयो वनस्पतयः आकाश आत्मा इत्यधिभूतम् अथाध्यात्मम् प्राणो व्यानो बाण उदानः समानः पितृदेवो भव आराध्यदेवो भव अतिथिदेवो भव यानि कर्माणि तानि देवयानि नोइतराणि तान्यस्माकं सुचरितानि तानि त्वयोमानस्यानि एतत्र ब्राह्मणं वरचिनः युक्ताः अलोक्षाधर्मकामास्यो यथा ते तत्र वर्तेरन् सत्यं ज्ञानवदन्तं ब्रह्म यो वेदवेदं गुहायां परमेभ्यो मन्यः सोमासु
नृसिंहगुरुं भजे श्री सच्चिदानंद शिवाभिनव्य नृसिंह भारत्यभिधान्यतेन्द्रान् विद्यानिधेन् मन्त्रनिधेन् सदात्मनिष्ठां भजे मानव शम्भुरूपान् सदात्मध्याननिरतं विषयेभ्यः परान्मुखम् नवमि शास्त्रेषु निष्णातं चन्द्रशेखर भारतीं विवेकिनं महाप्रज्ञं धैर्योदायक्षमानिधिं सदाभिनवपूर्वन्तं विद्यातीर्थगुरुं भजे अज्ञानाञ्जनमेतीर्थं विद्यातीर्थं विवेकिनां सर्वेषां सुखदं तीर्थं भारतीतीर्थमाश्रये विद्याविनयसम्पन्नं वेदरागं विवेकिनं वन्दे वेदान्ततत्त्वज्ञं विदुषेखर भारतीम् अपारकरुणासिन्धुं निर्मलं ध्यान्तरूपिणं श्रीचन्द्रशेखर गुरुं प्रणमामि मुदान्वहम् न कर्मणा न प्रजया धनेन त्यागेनैकेन तत्त्वमानशः परेण नागन्निहितं गुहायां विभ्राजते तद्यतयो विशन्ति वेदान्तविज्ञानसुनिष्ठितार्थाः सन्न्यासयोगाद्यतयः शुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ति सर्वे नक्तं विपातं परमेश्वरोदयत्पुण्डरीकं पुरमध्यसर्गस्थं तत्रापि नक्तं गगनं विशाखस्तस्मिन् यदन्तस्तदुपासितव्यं यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिर्यस्य यः परः स महेश्वरः श्रीमत्परमहंस परिव्राजकाचार्यवर्या पदवाक्यप्रमाणपारावारपारेणा यमनियमासनप्राणायामप्रत्याहारधारणाध्यानसमाध्यष्टाङ्गयोगानुष्ठाननिष्ठा नमश्चक्रवर्ते अनाद्यविच्छिन्नः
श्रीमज्जगद्गुरु श्री श्री विधुशेखर भारती महास्वामिनां च शरणारविन्दयोः साष्टाङ्ग प्रणामान् समर्पयामः। शरणं पवित्रं विरलं पुराणः फलिनीर्या फला पुष्पायाश्च पुष्पिणी बृहस्पति प्रसूतास्तानो मुञ्चन्त्वमुहसः। इदं फलं मया देव स्थापितं पुरतस्तव तेन मे सुफलावाप्तिर्भवेत् जन्मनि जन्मनि। चरण बिन्दाभ्यां नमः। वेदान्तेन प्रतिष्ठितः तस्य प्रकृतिरेण तस्य पारे भुवनस्य महतेन पृष्ठे महतो महीयान् शुष्केन ज्योतिपुंस्वमनः प्रविष्टः प्रजापतिष्करति गर्भे अन्तः यस्मिन् निरतं सञ्च विजेकं सर्वं यस्मिन् ब्रह्मवर्णं कवीनां सर्वे निमेषादित्ये विद्युतः पुरुषादते
आगे प्रार्थनार्थ पंच ఈ పంచగవ్యం అనేటువంటిది అన్ని గోవులు వచ్చేటువంటి పంచ అంటే 5 గవ్యం అంటే ఆవు వచ్చేటువంటి గోచరం అంటారు. గోమూత్రం గోచరం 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 తీసుకో తీసుకోండి తీసుకోండి ఓం అస్య యాగస్య విశ్వతో భవంతి ప్రార్థితాం సుప్రసన్నాః కరిష్యామః కర్మేణం విధిపూర్వకం
ओम महालक्ष्मी पूजा कर्म करिष्ये आदौ नित्यप्रदा सिद्ध्यर्थं श्रीमहागणपति ब्रह्मणां ब्रह्मणस्पदान शृण्वन् श्री महागणपतये చూడు రావడం लोकाकामुषितनन्दिनि मातर्ममाभिनन्दितं सकलगुणमुक्तिनि ओ देवतायै नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि ओं हिरण्यवर्णां हरिणीं स्वर्णरजतस्रजां रुद्रां हिरण्मये लक्ष्मीं ओं महालक्ष्मी नमः आवाहयामि गंगामश्वं दुर्गामहं गो महालक्ष्मी नमः आसनं कल्पयामि अश्वपूर्वामृतमध्यामस्नानं प्रबोधिनीं श्रियं देवीर्मपदे श्रीर्मादेवीर्जुषदां गो महालक्ष्मी नमः ॐ कांसो स्मितां हिरण्यप्राकारां ज्वलन्तीं दृप्तां तर्पयन्तीं अम्बे स्थितां रत्नवर्णान्तां विष्णुपक्वये श्रियं श्रियं लोके देवदुष्टावधारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेण श्रियां त्वां वृणे ॐ महालक्ष्मी नमः मुखे शुद्ध आचमनीयं समर्पयामि स्नपयामि ॐ आपोहिष्ठापयो भुवस्तान ऊर्जे दधातना महेरणाय चक्षसे यो वश्यवदबोधसस्तस्य भाजयते हरः शरीरमातरः तस्मारङ्गमामभोजस्य क्षजादिजन्वथा आपो जलजथा जनः आदित्यवर्णे तपसोऽधिजातो वनस्पतिः सर्ववृक्षोऽधबिल्वः तस्य फलानि तपसानुदण्डमायान्दरायाष्टबाह्या लक्ष्मीः गो महालक्ष्मी नमः शुद्धोदकस्नानं समर्पयामि स्नानाङ्गं शुद्ध आचमनीयं समर्पयामि ओहिमान् देवसः कीर्तिष्टमविनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे वासो ददाति सर्वदेवत्यं वै वासः सर्वा एव देवताः प्रीणाति ॐ महालक्ष्मी नमः वस्त्रं समर्पयामि क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभोधमस्तवृद्धिं च सर्वान् निर्मलमेघात् ॐ महालक्ष्मी नमः उपवीतार्थेऽक्षरान् समर्पयामि पुस्तकोपवीतान्ते आचमनीयं समर्पयामि हिरण्यपात्र
भूतानान्ताविहोपक्वये श्रियम् शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तुते ॐ महालक्ष्मी नमः हरिद्राचूर्णं समर्पयामि सचित्रचित्रं चिदयं तमस्मै चित्रक्षत्रचित्रं वयोधां चन्द्रं वयं पुरवेलं चन्द्राभिर्गृणते सहका भवाकोटिं वाचः सत्यमशीमहे पशूनां रूपमन्नस्य वयश्रेषयतां यशः ॐ महालक्ष्मी नमः अक्षतां समर्पयामि कर्दमेन प्रजा भूतां हे सम्भवकर्दमा श्रीमत्त्रिपुरसुन्दर्यै नमः ॐ श्री शिवायै नमः ॐ श्री शिवशक्त्यैक्यरूपिण्यै नमः ॐ श्री ललिताम्बिकायै नमः ॐ श्री गोमहालक्ष्म्यै नमः नामपूजां समर्पयामि ॐ आपसृजन्तस्निग्धानिधिक्रीडवसमे गृहे देवीं मातरं श्रियं वासय मे कुले ॐ महालक्ष्मी नमः धूपमाघ्रापयामि आर्द्रां पुष्करिणीं पुष्टलक्ष्मी नमः दीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि नैवेद्यम् आर्द्रायः करिणी यस्मिन् पिङ्गलां पद्ममालिनीं चन्द्राभिहन्मयीं लक्ष्मीं जातवेदो महावः ॐ महालक्ष्मी नमः गुडान्ननैवेद्यं निवेदयामि एकदा ब्रह्मणो वहति एकथैव यजमानः युष्मेतो दधाति ॐ महालक्ष्मी नमः कर्पूरनिराजनं दर्शयामि नीराजनानन्तरं शुद्ध आचमनीयं समर्पयामि तस्मै प्रजापति वेदोक्तमन्त्रपुष्पाणि समर्पयामि प्रदक्षिणं చేసేసుకొని నమస్కారం చేసుకోండి యాని కాని చ పాపాని జన్మాంతరగతాని చ కాళిదాసం ప్రదక్షిణ పదే పదే పాపం భావ కర్మ భావాన్ భావసంభవః రాజమాన్ కృపయాదేవ శరణాగతవత్సల అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్య భావే రక్ష రక్ష జగదీశ్వరీ आद्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् महालक्ष्मी नमः प्रसन्नार्घ्यं समर्पयामि प्रार्थनां करिष्ये मंत्रहीनं क्रियाहीनं भक्तिहीनं महेश्वरी सरस्वती वाजे वाजे आपने समाराध बहुत
మీరు అట్రండి.
పూర్ణావధి కార్యక్రమం ఉంటుంది కాబట్టి అందరూ కూడా భక్త మహాశయులు అందరూ నమస్కారం చేసుకోవాలి. మహాగణపతికి సంకల్పించుకున్నటువంటి మహాకుంభాభిషేక కార్యక్రమం అంతా కూడా ఎలాంటి విఘ్నాలు లేకుండా నిర్విఘ్నంగా జరిగి పరిపూర్ణమైనటువంటి ఆ కాశీ విశ్వేశ్వర స్వామి వారి పరిపూర్ణమైన అనుగ్రహం మనకు రావాలని చెప్పి మనం గణపతిని ప్రార్థన చేసుకొని ఇప్పుడు మరికొద్దిసేపట్లో ఆ గణపతి హోమ పూర్ణావధి కార్యక్రమం అవుతుంది కాబట్టి భక్తులందరూ కూడా ఆ పూర్ణావధి కార్యక్రమాన్ని వెలిగించి స్వామివారి అనుగ్రహాన్ని పొందగలరు. राज्याय देवसूराजा भवति। రండి, నమస్కారం చేసుకోండి. రాజు గారు రండి. రామ్మా నువ్వు सर्वा एव देवता प्रेणाति मूर्धानं दिवो रगेन्द्रहिर्यामहि कवियो संराजमति भिञ्जना पात्रं जनयन्त देवाः या फलिनीया फला पुष्पायाश्च पुष्पिणीः बृहस्पति प्रसोदास्तानां जन्मगोहसः अग्नये वैश्वास्पदा नमो व्रातपतये नमो गणपतये नमः प्रभवतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा महागणपतय इदं नमः। चत्वारि पंच षट् सप्त अष्टौ नव दश एकादश द्वादश। ओम सप्तमे अग्ने समिधः सप्तदिक्पाः सप्तऋषयः सप्तधाम प्रियाणि सप्तहोत्राः सप्तधात्वा यजन्ति सप्तयोनिः प्रणस्वाहितेन स्वाहा। अग्नये सप्तगत इदं नमः। उत्तमाञ्जुहोति सर्वमेवोऽर्हाति सर्वमेवाप्नोति अथो योगमेवोऽर्हाति अस्यामेव प्रतिष्ठते वसोऽर्धाञ्जुहोति वसो मेधारा सदिवा एषा पूजते हृदस्य मायेन मेषा धारा पुष्पिल्लोके बिल्वभारो प्रतिष्ठता कृत महागणपति पूर्णावधि मुहूर्त सुमुहूर्तोऽस्मिन् गृह्णन्तु सुमुहूर्तोऽस्तु। श्याम श्रीश्याम शिवरात्मशवो मातृन्दां श्याम श्याम अपोषदयोगं स्मृतयो मातृन्दां आयां श्रीयस्सं संवत्सरो जगन्मातृन्दां ब्रह्म वस्तु आयुष्य वस्तु आरोग्य वस्तु नमः
सुधाराये अस्मान् विश्वाय देवमजुनान् विद्वान् द्विजोऽध्यस्मद्युहुराणमेनः भोजिष्ठान् तेन ममुक्तिं विधेम रवशुक्राय भाववे भरध्वम् हव्यम् अतिञ्चाग्रजे सुपूतम् यो दैव्यादिमानुषा जनोवंशी अन्तर्विश्वानि विद्मनादिगाति अच्छागिरो मतयो देवयन्तीः अग्नेयन्तिर्द्रविणं भिक्षमाणाः सुसन्दृशको सुप्रतीकं पुष्पञ्चम् हव्यमाह परतिं मानुषाणाम् अग्नेत्वमस्मद्युजोऽध्यमीवाः अदग्नित्रा अभ्यमन्तकृष्टीः पुनरस्मभ्यकं सुनिताय देव क्षां विश्वेभिर्जले धैर्यदत्र अग्नेत्वं पारयामव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओश्च पृथ्वे बहुलान पूर्वी भवातोकायतनया जशंयोः प्रकारगोमननावच्यमानाः देवद्रीचीर्नयथदेवयन्तः दक्षिणावाड्वाजने प्राच्येति अविर्भरं जग्गजे घृताची सकृते अग्ने नमः द्विस्ते नमः त्रिस्ते नमः चतुस्ते नमः पञ्चगर्भस्ते नमः दशगर्भस्ते नमः शतगर्भस्ते नमः आसहस्रगर्भस्ते नमः अपरिमितगर्भस्ते नमः नमस्ते अस्तु मामाहि पुंसीः नमस्ते गारुहवद्याय अंदर चपड़े नमस्ते गारुहवद्याय नमस्ते दक्षिणाग्नये नमः आहमनीयाय महावेद्यै नमो नमः काण्डद्वय उपपाद्याय कर्म ब्रह्म स्वरूपिणे स्वर्गापवर्ग रूपाय यज्ञेशाय नमो नमः यज्ञेशाच्युत गोविंद माधव अनंत केशव कृष्ण विष्णु ऋषिकेश वासुदेव नमोस्तुते स्वस्ति श्रद्धां मेधां यशः प्रज्ञां विद्यां बुद्धिं श्रियं बलं आयुष्यं तेजः आरोग्यं देहि मे हव्यवाहन श्रियं देहि मे हव्यवाहन ओम नमः इति మీ గోత్రాలు మీ పేర్లు చెప్పుకొని నమస్కారం చేసుకోండి.
परमेश्वर परमेश्वरी कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणादेति समर्पयामि सदोजं शिवाभिवर्षणः इति प्रसादं स्वीकृत्य